ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरिदिमन्तोष्टुज्यमानोऽप्यगुणो विभुर्विजयते नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्वरप्रकरणं पठन्तः स्मः। तत्र साधारणस्वरप्रकरणस्य अन्तिमः पाठः अस्माकं प्रकरणे गतपाठः सम्पन्नः, सप्तमः पाठः। अत्र सर्वादौ तावत् विगतपाठे आरब्धस्य देवब्रह्मणोरन्वात्तः इत्यस्य सूत्रस्य अर्थः विचारितः। देवब्रह्मणोः स्वरितस्य अनुदात्तः स्यात् सुब्रह्मण्यायाम् इति अर्थः दृष्टः। देवा ब्रह्माण आगच्छता इति उदाहरणं तत्र दृष्टं। ततः स्वरितात् संहितायाम् अनुदात्तानाम् इति अग्रिमं सूत्रं पठितम्। अस्य अर्थः दृष्टः। स्वरितात् परेषाम् अनुदात्तायां संहितायाम् एकश्रुतिः स्यात्। इमं मे गङ्गे यमुने सरस्वती इति अत्र एकश्रुतिविधानं दृष्टम्, उदाहरणं दृष्टं। तदनन्तरं सूत्रं पठितम्। उदात्तस्वरितपरस्य सन्नतरः इति अग्रिमं तत्र सूत्रमस्माभिः पठितम्। उदात्तस्वरितौ परौ यस्मात् तस्य अनुदात्ततरः स्यात्। अनुदात्ततरविधानम् एतेन सूत्रेण कृतं। सरस्वती शुतुद्रि व्यचक्षयत्स्वः इति पठितं। ततः तत्र अग्रिमसूत्रार्थं तस्य वर्माम्रेडितमिति आम्रेडितसंज्ञकं सूत्रं स्मारितं। तत्र द्विरुक्तस्य परं रूपम् अनुदात्तं स्यात् इति अर्थोपेतम् अनुदात्तञ्च इति अन्तिमं सूत्रम् अस्माभिः पठितं। दिवे दिवे इति उदाहरणं तत्र साधितम्। एवञ्च एते साधारणाः स्वराः अस्माभिः पठिताः। साधारण्येन विधानम् येषां स्वराणां ज्ञातम्। अयम् अन्तिमः सप्तमः पाठः साधारणस्वरप्रकरणस्य अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तावत् अग्रिमं प्रकरणम् आरभ्यते। धातुस्वराः अथ धातुस्वराः। धातुस्वराः इदानीं पठनीयाः वर्तन्ते। नाम धातुं निमित्तीकृत्य एव विशेषतया इमे तत्र स्वराः भवन्ति। तत्र अस्य धातुस्वरप्रकरणस्य अस्माकं क्रमे तत्र प्रथमः पाठः अधुना आरब्धो भवति। तत्र सर्वादौ अस्माभिः सूत्रं पठनीयं वर्तते। तस्य पठनं कथं कारयन्नस्ति व्याख्याता इति द्रष्टव्यं। व्याख्याता कथयति प्रकृतिः द्विधा भवति। भेदद्वयं प्रकृतेः व्याकरणशास्त्रे उच्यते। धातुः प्रातिपदिकञ्च। धातुरूपा काचित् प्रकृतिः भवति, प्रातिपदिकरूपिणी काचित् प्रकृतिः भवति। वयम् आदौ तावत् धातुस्वरान् पठिष्यामः। इदं प्रकरणमेव पृथक् कृतं वर्तते। ततः प्रातिपदिकस्वरान् वयं पठिष्यामः। तदपि प्रकरणं तत्र पृथगेव कृतं वर्तते। तत्र उच्यते तत्र धातुस्वराणाः धातोरिति नाम व्याख्याता कथयन्नस्ति, नाम धातुस्वरान् कथयति इति। तर्हि मूले सूत्रं दृश्यते धातोः। इदम् अष्टाध्याय्यां स्वरूपं द्वितीयं सूत्रं भवति। प्रथमं तु कृत्सु पठितम् अस्माभिः। नाम प्रथमं धातोः इति अधिकारः अस्माभिः तृतीयाध्याये पठितः। तत्र तिङाम् अपि च कृतां व्यवधानं पठितं। परन्तु अत्र तु भिन्ना व्यवस्था वर्तते। भिन्नः अध्यायः, भिन्नः पादः, भिन्ना अनुवृत्तिः, अतः सूत्रार्थोऽपि भिन्न एव अत्र सम्पद्यते। समीचीनं। तत्र व्याख्याता कथयति कर्षात् त्वतः इत्यतः अन्त उदात्त इत्यनुवर्तते।
कथं समग्रं सूत्रं कर्षात् त्वतो घञोऽन्त उदात्तः इति। अतः अन्तः इत्यस्य उदात्तः इत्यस्य च पदस्य अत्र अनुवर्तनं भवति। सम्यक्। तत्र उदाहरणम् अधुना वयं पश्यामः। व्याख्याता कथयति तदाह अन्त उदात्त इति। अस्तु, गोपायेति गोपायतम्। यद्यपि इदम् उदाहरणं स्वरप्रकरणारम्भे एव अस्माभिः तत्र चर्चितं वर्तते, परन्तु प्रकृते प्रसङ्गः अधुना नाम प्रकरणानुरोधेन अस्य सूत्रस्य अधुना पठनं क्रियमाणम् अस्ति इति कृत्वा अधुनैव इदम् अस्माभिः पठ्यते। पुनः एतत् क्रियापदमत्र साध्यते। गोपायेति व्याख्याता कथयति यकाराकारस्य उदात्तत्वे तम् इत्यस्य तास्यनुदात्तेत् इत्यनुदात्तत्वे उदात्तादनुदात्तस्य स्वरितः इति स्वरितः। सम्यक्। नाम सर्वापि रूपसिद्धिः अस्माभिः पठिता एव। वयं जानीमः यत् प्रकृते गुपूरक्षणे इति धातुः भवति, तस्य गुप् इति अवशिष्यते। ततः गुपूधूपविच्छि पणिपनिभ्य आयः इत्यस्मात् सूत्रात् आय इति प्रत्ययः भवति। गुप् आय लघुपदगुणः भवति गोपाय, तथा सनाद्यन्ता धातवः इत्यनेन सूत्रेण तस्य धातुसंज्ञा भवति। सम्यक्। गुप् इति मूलतः यः धातुः, तत्र यः उकारः वर्तते तस्यापि अत्र एकदेशीवद्भावेन अन्तत्वं मन्यते। अतः स एव आद्यः, स एव मध्यमः, स एव अन्त्यः इति कृत्वा तस्य एव तत्र अन्तोदात्तत्वं प्रकृतसूत्रेण भवति। पुनः आयप्रत्ययानन्तरं गोपाय इत्यस्य सिद्धेः अनन्तरं नाम गोपाय इति एतावतः शब्दस्वरूपस्य सिद्धेः अनन्तरं सनाद्यन्ता धातवः इत्यनेन सूत्रेण तत्र पुनः धातुसंज्ञा भवति। अतः यकारात् परतः यः अकारः अस्ति तस्य धातोः इत्यनेन सूत्रेण उदात्तविधानं भवति। तर्हि ततः तदेव लोटि मध्यमपुरुषे द्विवचने थस् इति प्रत्ययः भवति। तस्य स्थाने तमादेशः भवति। तस्थस्थमिपान्तान्तन्तामः शब्दविकरणप्रत्ययः पररूपं गोपायतम् इति भवति। ततः अग्रे सूत्रं पठिष्यते। व्याख्यातरा उक्तमेव खलु तास्यनुदात्तस्य इति स्वरितः। तास्यनुदात्तेङ् इतुपदेशाल्लसार्वधातुकमनुदात्तमह्निमनोः इत्यनेन तम् इत्यस्य स्वरः उदात्तः भवति। तस्य च उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं भवति। अतः गोपायतम् इत्यत्र यकारोत्तरवर्तिनम् अकारं वर्जयित्वा तत्र ततः प्राक्तनं स्वर नाम अच् द्वयं किं गो इत्यत्र ओकारः, पा इत्यत्र आकारः, अनयोः अनुदात्तत्वं भवति। तम् इत्यत्र विद्यमानः यः स्वरः सः तु स्वरितः भवति। तस्य च स्वरितविधानम् अस्माभिः अधुनैव अत्र पठितं ज्ञातम् इति अस्ति। ततः अग्रे व्याख्याता किं कथयति इति पश्यामः। बहुवचनस्य वस्नसौ इति नसादेशस्य स्वरितात् संहितायाम् इति प्रचयापरपर्याया एकश्रुतिः। एषा या पङ्क्तिः अत्र उक्ता वर्तते सा उदाहरणे अन्यत् पदमपि दृश्यते खलु, नः इति। तस्य पदस्य कृते उच्यमाना वर्तते। किं बहुवचनस्य वसनसौ इति नसादेशस्य नाम नस् इति आदेशः भवति खलु अस्मच्छब्दस्य स्थाने। स्वरितात् संहितायाम् अनुदात्तानाम् इति प्रचयापरपर्याया एकश्रुतिः नाम एकश्रुतिविधानमेव तत्र भवति। यस्याः प्रचयः इति नाम भवति। नाम उदात्तः नास्ति अत्र विद्यमानः स्वरः, अनुदात्तः अपि नास्ति, न च स्वरितः वर्तते इति तत्र उच्यते। ततः अग्रिमम् उदाहरणम् असि सत्यः इति अस्ति खलु। असि सत्यः कथयति अस्तेः सिप् नाम असभुवि इति धातुः भवति खलु। तर्हि धातोः एव प्रकृते धातोः इति सूत्रेण अन्तोदात्तत्वं विधीयते। सम्यक्। व्याख्याता रूपसिद्धिं दर्शयन् अस्ति। अस्तेः सिप् तासस्तेयोर्लोपः इति सलोपः नाम
सकारस्य लोपः भवति। तर्हि मध्यमपुरुषस्य एकवचने प्रकृते सिप् इति प्रत्ययः भवति, तत् सि इति अवशिष्यते। सम्यक्। अकारस्योदात्तत्वं केन? धातोः इत्यनेन सूत्रेण। ततः परः परस्य स्वरितः केन? उदात्तादनुदात्तस्य स्वरितः। अपि च प्रकृते सिप् प्रत्ययः पित् वर्तते खलु, अतः अनुदात्तौ सुप्पितौ इति सूत्रेण तस्य अनुदात्तत्वं भवति। अनुदात्तौ सुप्पितौ इत्यनेन। पुनः उदात्तादनुदात्तस्य स्वरितः इत्यनेन तत्र स्वरितविधानं जायते। अतः तदेव उक्तं व्याख्यात्रा, ततः परस्य स्वरितः। सत्यशब्दविषये व्यवस्थां कृते। सत्यशब्दे सकारस्य उदात्तस्वरितपरस्य इत्यनुदात्ततरादेशः इति कथ्यते। तत्र अनुदात्ततरादेशो भवति इति। सत्य इत्यत्र सकारात् परतः विद्यमानः आकारः तस्य एवं खलु। अग्रे कथयति। अग्रे तु अग्रिमसूत्रस्य विषये चर्चा आरब्धा। अस्मिन् सूत्रे प्रकृते एतावदेव उक्तं वर्तते, धातोः इत्येतस्य विषये इति अस्ति अत्र विशेषः। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमसूत्रं प्रति व्याख्यात्रा इङ्गितं कृतं वर्तते। स्वपादि मूलं पश्यामश्चेत् तत्र सूत्रं दृश्यते। स्वपादिहिंसामच्चनिठि इति। अस्य सूत्रस्य आदौ पदच्छेदं पश्यामः। तत्र स्वपादिहिंसाम् इति षष्ठीविभक्तेः बहुवचनान्तं प्रथमं पदं भवति। ततः अचि इति सप्तमी विभक्तेः एकवचनान्तं भवति। अच् इति शब्दस्य अनिटि इति अपि सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र स्वपादिहिंसाम् इत्यस्य विग्रहः द्रष्टव्यः। स्वप आदिः येषान्ते स्वपादयः भूरिः भवति। स्वपादयश्च हिंस च स्वपादिहिंसः तेषां स्वपादिहिंसां नाम इतरेतरयोगद्वन्द्वः अत्र भवति। अनिटि इत्यत्र तु न इट् अनिट् तस्मिन् अनिटि। सम्यक्। नैतत्पुरुषसमासः च अयं द्रष्टव्यः। तत्र आदिः सिचोन्यतरस्याम् इत्यस्मात् सूत्रात् आदिः इत्यनुवर्तते। अपि च व्याख्याता कथयति, तास्यनुदात्तेत् इत्यतः लसार्वधातुकम् इत्यनुवर्तते। एवं खलु। तास्यनुदात्तेङ् सार्वधातुकमनुदात्तमह्निमङोः इत्यस्मात् लसार्वधातुकं तस्य सप्तमी विभक्त्यन्ततया अत्र विपरिणामः भवति। तदेव कथयति व्याख्याता। अनुवर्तते तत् अचि अनिटीति सम्बन्धात् इदं सप्तम्यन्तं सम्पद्यते। नाम आभ्यां सह सम्बन्धकारणात् अस्य सप्तम्यन्ततया विपरिणामः अत्र भवति, अवगन्तव्यः। सम्यक्। तदाह अनित्यजादावित्यादि सूत्रार्थः। स्वपादीनां हिंसेश्च स्वपादयः धातवः केचन वर्तन्ते। स्वपादि गणपठिताः केचन धातवः परिगण्यन्ते। अवान्तरगणः सह कल्प्यते। अपि च हिंसधातोः हिंसेश्च अनित्यजादौ लसार्वधातुके परे। नाम अनिट् अजादिः लसार्वधातुकः नाम लकारस्य स्थाने आदेशत्वेन सम्पन्नः सार्वधातुकसंज्ञकः यः प्रत्ययः सः अजादिः स्यात्, परन्तु अनिट् अपि स्यात्। नाम इट् कारणात् तस्य अजादित्वं जातं भवेत्
इति न भवेत् इति भावः। इति सूत्रस्य अर्थः इति अत्र उच्यते। किमुच्यते? लसारुधातुके परे आदिरुदात्तः वा स्यात् इति। एवं खलु। आदिस्य चोन्यत्र स्याम् इत्यतः आदिः इति अनुवर्तितमेव। अत्र उदात्तश्रवणं जायते खलु, नाम आदिरुदात्तः स्यात्, तस्य कर्षात् घञोन्त उदात्तः, नाम गतसूत्रे ततः अनुवृत्तिः लब्धा खलु, तस्य अत्रापि सम्बन्धः वर्तते धातोः इत्यत्र किल। धातोः इति यद्यपि दूरे अस्ति, द्विषष्टितमं सूत्रम्, इदं तु 88तमं सूत्रं भवति, ततः अत्र उदात्तः इत्येतस्य अनुवर्तनं द्रष्टव्यं भवति इति अवगन्तव्यम्। एवं खलु। अपि च आदिस्य चोन्यतर स्याम् इत्यतः अन्यतर स्याम् इत्यपि अनुवर्तते, अतः वा विकल्पार्थः अत्र लभ्यते इति। उदाहरणानि क्रमशः द्रक्ष्यन्ते। ततः पूर्वं तत्र कथयति अदाद्यन्तरगण इति मूले पश्यन्तु। स्वपादिरदाद्यन्तरगणः नाम मुख्यः गणः अदादिगणः भवति, तस्मिन् गणे अन्तः तत्र अयं गणः स्वपादिगणः मन्यते। आगणान्तादिति भावः। अत्र त्रयः एव धातवः भवन्ति, स्वप्, श्वस्, अन् इति इत्यस्ति। नाम अदादिगणस्य अन्ते अयं विषयः भवति, तत्र स्वप्, श्वस्, अन् एवं रीत्या गणः समाप्तिम् एति। एते त्रयः एव च तर्हि स्वपादिगणे अन्तर्भवन्ति इति भावः। सम्यक्। तत्र तर्हि आदिरुदात्तः खलु विधीयते। स्वपादिनां हिंसेश्च अनिट्यजादौ लसारुधातुके परे आदिरुदात्तः वा स्यात् इति। तत्र धातोः इत्यनेन अन्तोदात्तता प्राप्ता भवति, अन्तोदात्तस्वरः प्राप्तः भवति, परन्तु प्रकृतसूत्रेण तस्य आदिरुदात्तत्वं विधीयते इति भावः। स्वपन्त् इत्यस्य रूपसिद्धिं वयं जानीमः। मूलतः अत्र ईष्वपशये इति धातुः भवति। स्वप् नाम नीत् वर्तते सः धातुः स्वप्। स्वप् इति च तस्य अवशिष्यते। अतः तत्र यः वकारात् परतः अकारः, तस्य उदात्तत्वं धातोः इत्यनेन सूत्रेण प्राप्तं भवति, परन्तु प्रकृतसूत्रेण अन्तोदात्तत्वं तस्य भवति। ततः परतः झि स्थाने झ, तत्र अन्तादेशोऽपि भवति, अन्तादेशात् परं तस्य अजादित्वमपि सम्पद्यते, न च तत्र इडागमः अपि भवति। अतः लसारुधातुकमत्र अन्ति इति भवत्येव इति कृत्वा प्रकृते स्वप् अन्ति इत्यत्र वकारात् परतः यः अकारः, तस्य तत्र अन्तोदात्तत्वं भवति। वस्तुतः प्रकृते स्वप् इति धातुः अस्ति खलु, तत्र वकारात् यः अकारः वर्तते तस्य अन्तोदात्तत्वं वा भवतु, अपि च आद्युदात्तत्वं वा विहितं भवतु, उभयथापि भेदस्तु न खलु भवति। यतः वकारात् परतः अकारः एव तत्र उदात्तः भविष्यति। अन्तोदात्तत्वेन उदात्तः वा क्रियताम्, आद्युदात्तत्वेन वा उदात्तः क्रियतां, स्थास्यति सः उदात्तः एव खलु, न वा? इति चेत् सत्यम्। एकाच् धातुः यः स्वप्, तत्र तु क्लेशः नास्ति, परन्तु अनेकाच् यदि स्वप् धातुः प्रयुज्येत तत्र क्लेशः भविष्यति। ञङन्तात् वा ञङन्तात् वा अथवा सन्नन्तात् वा स्वप् धातुः यदि प्रयुज्येत, तर्हि तत्र तादृशप्रसङ्गे तत्र आद्युदात्तत्वमेव अपेक्षितं। तदर्थं प्रकृतसूत्रे स्वप् धातोः परिगणनस्य अस्ति प्रयोजनम् इति भावः। श्वसन्ति इत्यत्रापि तथैव द्रष्टव्यं। श्वसप्राणने इति धातोः इत्यनेन अन्तोदात्तत्वं प्राप्तं भवति, परन्तु प्रकृतसूत्रद्वारा आद्युदात्तत्वं विधीयते। शेषनिघातः तु उभयत्र द्रष्टव्यः। एवं खलु। उदात्ते लब्धे
ततः अनुदात्तं पदमेकवर्जम् इति अन्येषां स्वराणां तत्र अनुदात्तत्वमपि द्रष्टव्यं भवति। एवं खलु। ततः नाम अनुदात्त उदात्ताद् अनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानमपि तत्र तत्र द्रष्टव्यम्। सम्यक्। मम पुस्तके तत्र स्वराङ्कनं न कृतं वर्तते, पुस्तकान्तरे तु अस्ति इत्यस्ति। तृतीयमपि अत्र उदाहरणमस्ति। व्याख्यात्र उच्यमानमस्ति, परन्तु मूले मम पुस्तके लुप्तं वर्तते। हिंसन्ति इति तत्रापि तथैव। अयं तु धातुः साक्षात् सूत्रेव परिगणितः खलु। तत्र हिसि हिंसायाम् इति भवति, नुमागमः भवति हिंस्। ततः झिप्रत्ययः अन्तादेशः श्नं भवति। श्नान्नलोपः इत्यनेन नुमः नकारस्य लोपः भवति। श्नसोरल्लोपः इत्यनेन श्नमः नकारात् परतः विद्यमानस्य अकारस्य लोपः भवति। नकारस्य अनुस्वारादिकं सर्वं कृत्वा हिंस् इति भवति। हिंस अन्ति हिंसन्ति। सम्यक्। तर्हि प्रकृते अपि तदेव धातोः इत्यनेन उदात्तत्वं भवति, परन्तु एतेन आद्युदात्तत्वं भवति, नाम अन्तोदात्तत्वं न आद्युदात्तत्वं भवति। ततः शेषनिघातः भवति। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानमपि भवति। हिंसन्ति इति प्रयोगः तत्र सिद्धः भवति इति। सम्यक्। लसार्वधातुकपरकत्वमपेक्षितं, तत्सर्वं वयं पश्यन्तः एव स्मः। झि झ झ झि इति तस्य नाम लस् लादेशः यः झि इति अस्ति, तस्य झकारस्य कश्चन आदेशः, अन्तादेशानन्तरं तत्र अजादित्वं सम्पद्यमानं वर्तते। एवं किल इत्यस्ति। व्याख्यातः कथयति तदेव। हिंसायां रुधादिः श्नान्नलोपः श्नसोरल्लोपः तदेव पठिताः विधयः अत्र स्मारिताः। अग्रे कथयति मूले पक्षे प्रत्ययस्वरेण मध्योदात्तता इति। नाम विकल्पेन खलु यस्मिन् पक्षे प्रकृतसूत्रेण आद्युदात्तत्वं न भवति, तत्र प्रत्ययस्वरेण अन्तोदात्तता भवति। प्रत्ययस्वरः नाम आद्युदात्तश्च, प्रत्ययः परश्च आद्युदात्तश्च इति खलु उच्यते। प्रत्ययस्य आदिः उदात्तः भवति इति खलु। ततः शेषनिघातः नाम अनुदात्तं पदमेकवर्जम् इति जातं। ततः पुनः सर्वत्रापि उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं भवति। एवञ्च प्रकृते त्रिषु स्वरेषु लब्धेषु सर्वत्र स्वपन्ति श्वसन्ति हिंसन्ति इत्यादिषु मध्ये तत्र उदात्तस्वरः लब्धः भवति, आद्युदात्तश्च इत्यनेन। एतत् पक्षे पाक्षिकः अयं विधिः, यत्र स्वपादिहिंसामच्चनिटि इत्यस्य सूत्रस्य प्रवृत्तिः न भवति तत्र इत्यस्ति। अग्रे नित्येवेष्यते इति। तत्र नाम ङिति एव इदम् इष्यते। व्याख्याता कथयति वृत्त्यनुरोधात् एतदुक्तं। काशिकायाम् इत्थम् उक्तं वर्तते। अयं विधिः नाम स्वपादिहिंसामच्चनिटि इति ङिति प्रत्यये परतः एव भवति इति। एवं खलु। सार्वधातुकमपि अपि सार्वधातुकम् इदवत् स्यात् इति वयं जानीमः खलु। एवं खलु। यथा स्वपन्ति श्वसन्ति हसन्ति इत्यादिषु सर्वत्र दृष्टमेव, परन्तु तत्र पश्यन्तु मूले उक्तं खलु नेह स्वपानि हिनसानि। नाम स्वपानि लोटि मध्यमपुरुषे, लोटि उत्तमपुरुषस्य एकवचने, हिनसानि इदमपि लोटि उत्तमपुरुषस्य एकवचने। सम्यक्। प्रकृते मिप् सह पित् भवति,
अपित् सार्वधातुकं ङितवत् भवति, पित् सार्वधातुकं ङितवत् न भवति। अतः ङितपरकत्वाभावात् प्रकृते आद्युदात्तत्वविधानमपि न भवति खलु। पित् ङित् न भवति एवं किल, अङित् अस्ति सः। अतः धातोः इत्यनेन अन्तोदात्तत्वं भवति। अनुदात्तौ सुप्पितौ इत्यनेन प्रत्ययस्य तत्र स्वरयोः अनुदात्तत्वं भवति। अतः उदात्ताद् अनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं भवति। नि इत्यस्य तु एकश्रुति प्रकृते एकश्रुतिः जायते। अस्तु, व्याख्याता अत्र किं किं कथयति तदपि पश्यामः। कथयति, भाष्ये तु प्रायेणेदन्न दृश्यते, नाम ङित्येवेश्यते इति काशिकायां यद्दृश्यते तच्च प्रकृते यत् स्वीकृतं ग्रन्थकारेण तत् सत्यं, परन्तु भाष्ये इदं नास्ति इति कथयति। नागेशः अपि कथयति नैतद्भाष्ये दृष्टम्। अस्तु, अग्रे कथयति, एवञ्च हिनसानीत्यत्राद्युदात्तत्वमपि पक्षे भवति, नाम भाष्ये न दृश्यते इति कारणात् इत्यस्ति। ततः यदि तु आद्युदात्तत्वं पक्षे नेष्यते तर्हि व्यवस्थितविभाषाश्रयणा न। केचित्तु स्वपानीत्यत्र स्वपानीत्यत्रैतदाभावे प्रकृतसूत्रेण यत् आद्युदात्तत्वं कृतं तदभावे धातुस्वरेण नैव आद्युदात्तत्वं खलु कृतम्। अस्तु, धातुस्वरेण आद्युदात्तत्वम् एवेति विशेषाभावादयं विधिः न प्रवर्तते। तत्साहचर्यात् हिनसानीत्यत्राप्ययं न प्रवर्तते इति वृत्तिकाराशयं कल्पयन्ति। वृत्तिकारस्य एवं रीत्या अर्थकल्पनम् अथवा आशयग्रहणं कुर्वन्ति केचन इति भावः। अस्तु, हिनसानि कथयति, अत्र श्नमः तन्मध्यपतितस्तद्ग्रहणेन गृह्यते। तन्मध्यपतिन्यायः प्रसिद्धः खलु। इति न्यायात् धातुग्रहणे नकारात् अकारः उदात्तः, ततः परस्य स्वरितत्वम्, उदात्ताद् अनुदात्तस्य स्वरितः, एवं खलु। अनिटि इत्यस्य प्रत्युदाहरणं कथयति, यच्च मूलेन उक्तं वर्तते। अनिटि किं, स्वपितः। अत्र कृतप्रत्यये परतः इडागमः भवति। रुदादिभ्यः सार्वधातुके इतीट् द्विवचने अस्ति एतत्। सार्वधातुके परतः इडागमः भवति। स्वपिति स्वपितः एवं खलु, स्वपन्ति एवं रीत्या रूपाणि भवन्ति खलु। अतः इडादौ परतः तु प्रकृते तत्र स्वपादिहिंसामच्चिनटि इत्यनेन सूत्रेण आद्युदात्तत्वं न भवति इति अस्ति विशेषः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना अग्रिमं सूत्रं पठामः। तत्र अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। अभ्यस्तानां तत्र अष्टाध्याय्याम् अपि षष्ठाध्याये साक्षात् अग्रिममेव इदं सूत्रं भवति। अभ्यस्तानामादिः इति, अभ्यस्तानाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति। आदिः इति तत्र प्रथमाविभक्तेः एकवचनान्तं भवति। कर्षात्वतो ह्योन्त उदात्तः इत्यतः उदात्तः इत्यनुवर्तते। अपि च आदिसिचोन्यतरस्याम् इत्यतः आदिः इति वर्तमाने पुनरादिग्रहणं नित्यार्थं। पुनः नाम ततः एव आदिः इति अनुवर्तयितुं शक्यते, तथापि आदिग्रहणं यत् कृतं तन्नित्यार्थं वर्तते इति। सम्यक्। अन्यथा आदिग्रहणं किं कथयति, अन्यथा आदिग्रहणसम्बद्धम् अन्यतरस्यां ग्रहणम् अनुवर्तेत इत्यस्ति। ततः च विकल्पः फलितः स्यात्, तन्मा भूत् एतदर्थं नाम नित्यतया प्रकृतसूत्रेण आदिर्दात्तविधानं स्यात्, तदर्थं प्रकृते आदिः इत्यनुवर्तमाने पुनः आदिः ग्रहणं कृतं वर्तते इति
कथिति व्याख्याता तत् नागेशेनापि इदमेव उक्तं वर्तते आदिरित्यनुवर्तमाने पुनरादिग्रहणं नित्यार्थम् इति। अस्तु एवं स्वपादिहिंसामच्नटि इत्यतः अचि अनिटि अनयोः अनुवर्तनं भवति लसार्वधातुकम् इति सप्तम्यन्ततया विपरिणमय्य लसार्वधातुके इत्येवं रीत्या प्रकृते लभ्यते। सूत्रार्थः द्रष्टव्यः। तत्र आम् कथयति अनिट्यजादौ लसार्वधातुके परे नाम तादृशे लसार्वधातुके परतः परे यः अनिट् भवतु अविद्यमानः इट् अनिट् इति विग्रहः कर्तव्यः इति मम भाति। तत्र स्वपादिहिंसामच्निटि इत्यत्र तस्यैव अनुवर्तनं प्रकृते भवति, अतः एव अर्थसङ्गतिः जायते। अस्तु अनिट्यजादौ नाम अनिटि अजादौ लसार्वधातुके परे अभ्यस्तानाम् आदिरुदात्तः अभ्यस्तानां यः आदिः भवति सः उदात्तः भवति इत्युच्यते। अभ्यस्तेषु उभे अभ्यस्तम् इत्युच्यते खलु। तत्र यः आदिः तस्य उदात्तत्वं भवति इति। अभ्यस्तसंज्ञा यस्य भवति तस्य आदिः अच्ययः सः उदात्तः भवति इति भावः। उभे अभ्यस्तमिति षष्ठाध्याये एव खलु पठ्यते। अतः यस्यापि द्वित्वं कृतं वर्तते तस्य अभ्यस्तसंज्ञा भवति इति अपि बुद्धौ स्थापनीयम्। व्याख्याता तु मूले अप्रदत्तं प्रत्युदाहरणं कथयन्नस्ति। वयम् आदौ तावत् उदाहरणानि दृष्ट्वा गच्छामः। नैव उदाहरणानां विषयेपि कथयति, परन्तु ततः पूर्वमेव प्रत्युदाहरणम् उपस्थापयन्नस्ति। कः व्याख्याता वस्तुतः तन्न युज्यते। आदौ उदाहरणानि बोधनीयानि, तदनन्तरं प्रत्युदाहरणम् उपस्थापनीयं। नाम ग्रन्थकारस्य यथा शैली भवति तदनुसारं कथयामि। अस्तु वयं तदुभयमपि पश्चात् द्रक्ष्यामः। व्याख्यायाम् आदौ वयम् उदाहरणोन्मुखाः भवामः। ये ददति प्रिया वसु, अत्र ददति इत्यत्र अस्ति विचारः। दा धातुः जौहोत्यादिकः वयं जानीमः। दा धातोः लट् तत्र प्रथमपुरुषस्य बहुवचने झि प्रत्ययः भवति। शप् भवति, तस्य तु जुहोत्यादिभ्यः श्लुः इत्यनेन श्लुः जायते। श्लौ इत्यनेन धातोः द्वित्वं, तर्हि दादा झि अभ्यासहरस्वः दादा झि अभ्यस्तसंज्ञा भवति दादा इत्यस्य, एवं खलु। अतः अदभ्यस्तात् इत्यनेन अदादेशः भवति ददा अत् इ झि नाम झस्य अदादेशः खलु। इकारस्तु तथैव तिष्ठति ददा इ। श्नाभ्यस्तयोरात इत्यनेन आकारस्य लोपः भवति दद् क्षन्तव्यं ददा अति इति खलु। दद् अति ददति इति सिद्धं भवति। अत्र अति यः वर्तते किल सः अजादिः, अजादित्वं भजते, अनिट्कत्वं च भजते। अतः तादृशे लसार्वधातुके परतः अभ्यस्तसंज्ञकः यः वर्तते दद्, तत्र आदिः यः अच् वर्तते, नाम दकारोत्तर प्रथमः यः दकारः ततः परतः विद्यमानः यः अकारः, तस्य अभ्यस्तानामादिः इत्यनेन उदात्तत्वं जायते, आदिरुदात्तत्वं जायते। ततः ददति इत्यत्र शेषनिघातः, नाम अन्येषाम् अनुदात्तत्वं भवति। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानमपि जायते। उदात्तात् परतः अनुदात्तविधानं भवति, ततः अपि परतः विद्यमानस्य स्वरस्य अनुदात्तस्य एकश्रुतिविधानं जायते। अतः ददति इति रूपम् अत्र सिद्धं भवति। न वा इत्यस्ति विषयः। अग्रे अधुना व्याख्यातारं पश्यामः। अचि किं दद्यात्। दद्यात् इत्यत्र
लसार्वधातुकपरकत्वं यस्य वर्तते तस्य अजादित्वं न वर्तते। यासुड् भवति खलु, अतः यकारादित्वं तस्य सम्पद्यते यात् इत्येतस्य। अनिटि किं जक्षिथा, अत्र तु इडागमः अस्ति। लसार्वधातुकः सेट् कः वर्तते, सेट् वर्तते, न तु अनिट् वर्तते इति भावः। ये ददति इति उदाने दाने लटि झिः तस्य अदभ्यस्तात् इत्यदादेशः श्नाभ्यस्तयोरातः इत्यारोपः, तत्सर्वं चर्चितम्। सम्यक्। अग्रे मूले कथयति परत्वात् चित्स्वरमयं बाधते इत्यस्ति। चितः इति एकं सूत्रं, तेन अन्तोदात्तत्वं विधीयते। तदेव व्याख्याता चितः इत्यनेन विहितम् अन्तोदात्तस्वरमित्यर्थः। तस्य अत्र बाधः भवति। दधान इन्द्रे इति अस्ति। तर्हि तत्र दधान धाधातोः लट् लडश्चतुर्शानजावप्रथमासमानाधिकरणेन शानजादेशः भवति। श्लौ इत्यनेन द्वित्वम् अभ्यासः ह्रस्वः जष्ट्वम् अभ्यस्तसंज्ञादिकं कृत्वा श्नाभ्यस्तयोरात् इत्यनेन दधान इति शानजन्तः शब्दः सिद्धः भवति। अस्य च चिदन्तत्वं वर्तते। कुतः? शान च प्रत्ययः चित् वर्तते खलु। स्त्रीलिङ्गे तत्र दधाना इति रूपं भवति। एवं खलु, दधानाः इन्द्रे। प्रकृते तदेव नाम अभ्यस्तानामादिः इत्यनेन आद्युदात्तत्वं भवति। शेषनिघातः नाम अनुदात्तं पदमेकवर्जम्। उदात्तात् परतः विद्यमानस्य अनुदात्तस्य स्वरितविधानं भवति, ततः परतः विद्यमानस्य अनुदात्तस्य एकश्रुतिः जायते। शान च प्रत्ययः चित् इति कृत्वा चितः इत्यनेन सूत्रेण अन्तोदात्तत्वं प्राप्तम् आसीत्, परन्तु तस्य तदपि प्रबाध्य परतः, यतः लसार्वधातुकत्वं वर्तते किल। अस्य प्रवृत्तिः भवति चित्स्वरः बाध्यते। परत्वात् चित्स्वरमयं बाधते। चित्स्वरश्च अन्तोदात्तस्वरः इति भावः। सः न भवति, परन्तु अनेन आद्युदात्तत्वमेव भवति इति भावः। समीचीनं। व्याख्याता तदेव कथयति चित्स्वरमिति चितः इत्यनेन विहितमन्तोदात्तस्वरमित्यर्थः दधानेति लटशानजादेशः इति अयमेतावान् विशेषः अत्र भवति। समीचीनम्। अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र अग्रे भवति सूत्रम् अनुदात्ते च इति। अनुदात्ते इति सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। सम्यक्। तत्र अभ्यस्तानामादिः इत्यतः अभ्यस्तानाम् इति आदिः इति च अनुवर्तते। कर्षात् ततो घञोन्तोदात्तः इत्यतः उदात्तः इत्यनुवर्तते। तास्यनुदात्तेन गिदुदुदेशाल्लसार्वधातुकन्निमनोः इत्यतः लसार्वधातुकमित्यनुवर्तते। विभक्तिविपरिणामः तस्य पूर्वदत्रापि भवति, अतः सूत्रार्थः द्रष्टव्यः। अनुदात्त इत्यस्य विग्रहं कथयति व्याख्याता, पश्यन्तु। न विद्यते उदात्तः यस्मिन् इति बहुव्रीहिः तदाह अविद्यमानेत्यादिना। सूत्रार्थः द्रष्टव्यः। अविद्यमानोदात्ते लसार्वधातुके परे, एवं खलु। विग्रहः ज्ञातः खलु। न विद्यते उदात्तः यस्मिन्, अथवा अविद्यमानः उदात्तः यस्य। तर्हि अविद्यमानोदात्ते लसार्वधातुके परे अभ्यस्तानाम् आद्युदात्तः, नाम अभ्यस्तान्यगाः ये वर्तन्ते तेषाम् आदिः यः सः उदात्तः भवति इति भावः।
अग्रे कथयति व्याख्यात अन्यथा हि शास्त्रीय अनुदात्त नाम शास्त्रीयम् अनुदात्तमत्र न गृह्यते नीचैरनुदात्तः सः अनुदात्तः अनुदात्ते च इत्यत्र न गृह्यते प्रकृते तु अविद्यमानम् अनुदात्तं लसार्वधातुकभूतं यद् वर्तते तस्य विशेषणम् इदं वर्तते तदेव अन्यथा हि शास्त्रीय अनुदात्ते गृह्यमाणे मा हि स्म दद्यादित्यत्र नित्यत्वात् अन्तरङ्गत्वाद् वा इकारलोपे कृते आद्युदात्तत्वं न स्यात् बहुव्रीहौ विज्ञाते तु भवति हि शब्दः क्व प्रयुक्तः अविद्यमानोदात्ते लसार्वधातुके परे अभ्यस्तानाम् आदुदात्तः प्रायः अग्रिमः विषयः अयम् हि शब्दः हि च इति निघातविशेषार्थाभिः प्रकृतसूत्रे वा सूत्रार्थे वा हि शब्दः तु न प्रयुक्तः व्याख्यात्र उच्यमानः अस्ति अन्यथा हि शास्त्रीये अनुदात्ते नाम व्याख्यातुः पङ्क्तौ यः हि शब्दः प्रयुक्तः हि शब्दः हि च इति निषेधार्थः इति कथयति तस्य प्राप्तिः हि च इति इत्येतस्य प्राप्तिः प्रकृतप्रसङ्गे कथम् इति तु द्रष्टव्यम् अस्तु आदौ उदाहरणं पश्यामः दधासि रत्नं द्रविणं च दाशुषे इत्यस्ति तत्र दधासि इत्यत्र स्वरचर्चा कर्तव्या वर्तते दैवादिकः जुहोत्यादिकः अयं धातुः लुधान्यधारणपोषणयोः लट् मध्यमपुरुष सिप् ततः सः पित् भवति इति कृत्वा अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तत्वं भवति कस्य सि इत्येतस्य अतः यद् प्राप्तव्यं तदत्र लभ्यते वा इति द्रष्टव्यं यतः सूत्रे किमुक्तम् अविद्यमानोदात्ते लसार्वधातुके परे सम्यक् अस्तु पश्यामः तर्हि धातोः तत्र यः शप् प्रकृते विहितः भवति तस्य श्लुः भवति द्वित्वम् अभ्यासकार्यं दधासि नाम अभ्यासह्रस्वादिकं भवति दधासि इति भवति अत्र सत्यम् इदं पश्यन्तु दधासि इत्यत्र यः सि अस्ति तस्य अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तत्वं खलु विधीयते न वा अतः अविद्यमानोदात्तत्वम् अस्य लसार्वधातुकस्य सि इत्येतस्य अस्ति एव कुतः यतः सः उदात्तः नास्ति अनुदात्तः अस्ति अविद्यमानोदात्तः अपेक्षितः सः अस्ति एव खलु अतः प्रकृते अभ्यस्तसंज्ञकस्य यः द इत्यत्र दकारात् परतः विद्यमानः यः अकारः वर्तते तस्य प्रकृतसूत्रेण तद् आद्युदात्तत्वं विधीयते खलु ततः शेषनिघातः नाम अनुदात्तं पदमेकवर्जं भवति अनुदात्ताः जायन्ते सर्वेपि अपि च धा इत्यस्य स्वरः अत्र स्वरितः भवति उदात्ताद् अनुदात्तस्य स्वरितः इति नियमकारणात् समीचीनम् व्याख्यात्रा तु वस्तुतः अन्यथा हि शास्त्रीय अनुदात्ते गृह्यमाणे मा हि स्म दद्यात् इत्यत्र उच्यमानमस्ति व्याख्यातुः पङ्क्तौ हि इति तदर्थं न मा हि स्म दद्यात् इत्यत्र नित्यत्वात् अन्तरङ्गत्वात् इकारलोपे कृते आद्युदात्तत्वं न स्यात् बहुव्रीहौ विज्ञाते तु भवति हि शब्दः हि च इति निघातनिषेधार्थः क्व मा हि स्म दद्यात् इत्येतस्मिन् प्रयोगे अत्र च चर्चा कृता वर्तते यत् अनुदात्ते प्रकृते अनुदात्ते इत्येतस्य वक्तव्यस्य नाम अत्र बहुव्रीहि स्वीकारस्य कापेक्षा शास्त्रीयमेव अनुदात्तं खलु गृहीतुं शक्यते स्म परन्तु एषा चर्चा कौमुदीकारेण मूलेन कृता वर्तते प्रौढमनोरमायां कृता स्यात् शेखरकारः तु कथयति अत एव मा हि स्म ददहात् इत्यादौ नित्यत्वाद् इकारलोपे कृतेऽप्ययं स्वरः प्रवर्तत एव अभ्यस्तानां किम् इति किम् ऊर्णैरिति सः अग्रे प्रत्युदाहरणानि अपि कथयति अतः निघातनिषेधार्थः प्रकृतोदाहरणे हि शब्दः प्रयुक्तः वर्तते इति व्याख्यातुः पङ्क्तेः समन्वयनम् एवं मूले यद्यपि तद् नास्ति सम्यक् इति अयमस्ति अत्र कश्चन विशेषः।
समीचीनम्। अग्रे अग्रिमं सूत्रं वयं पठामः। व्याख्याता सूत्रं प्रति इङ्गितं करोति भीह्री इत्युक्त्वा। मूलसूत्रं पश्यामश्चेत् भीह्री भ्रूः मदजनधनदरिद्राजागरां प्रत्ययात् पूर्वं पिति इति भवति। सम्यक्। अत्र पदच्छेदं पश्यामः। भीह्री भ्रूः मदजनधनदरिद्राजागराम् इति तत्र षष्ठीविभक्तेः बहुवचनान्तं भवति। प्रत्ययात् पञ्चमी विभक्तेः एकवचनान्तं, पूर्वमिति प्रथमान्तं, पितिति सप्तम्यन्तं। भीश्च ह्रीश्च भृश्च हुश्च मदश्च जनश्च धनश्च दरिद्रा च जागृ च येषाम् इतरेतरयोगद्वन्द्वः भवति। इत्यस्ति विषयः। षष्ठी बहुवचने प्रकृते तदेव, नाम आमि परतः धातोः गुणः तु आर्षः द्रष्टव्यः। जागरां जागृ नाम ऋवर्णस्य अर्, जागर् आम् जागराम्, अन्यथा जागृणाम् इति खलु भवेत्। मातॄणां पितॄणाम् इतिवत् इति चिन्तयामि। एवं किल। प इत् यस्य सः पित्, तस्मिन् पिति। प्रकृते तदेव अभ्यस्तानामादिः इत्यतः अभ्यस्तानाम् इत्यनुवर्तते। क्षन्तव्य तास्यनुदात्तेङ्गितुपदेशाल्लसार्वधातुकमनुदात्तमन्यमनोः इत्यतः लसार्वधातुकम् इत्येतस्य अनुवृत्तिः भवति। अपि च कर्षात् ततो घञोन्त उदात्तः, एवं किल। उदात्तः इत्यपि प्रकृते अनुवर्तते। व्याख्याता किं कथयति पश्यामः। आद्युदात्तस्यापवादोऽयं तत्र मदिर्दिवादिः अस्तु। उदाहरणानि तु अग्रे द्रष्टव्यानि। न मदधातुः अस्ति खलु, तद्विषये कथयन्नस्ति। दिवादिः नाम दैवादिकः मदधातुः गृहीतः वर्तते। दरिद्राजाग्रौ अदादि खलु। तत्र दरिद्रा इति धातुः जागृ निद्राक्षये इति च धातुः यः अदादिगणस्थः भवति इति। अन्ये तु जुहोत्यादयः, अन्ये सर्वेपि धातवः प्रकृते जुहोत्यादिगणे गणस्थाः गृहीताः वर्तन्ते इति भावः। बिभेति जिह्रेति बिभ्रति इत्यादीनि उदाहरणानि इति कथयति व्याख्याता। भ्रियां मित् इत्यभ्यासस्येत्वम् अस्तु। ततः पूर्वं सूत्रार्थं पश्यामः। भी प्रभृतीनाम् अभ्यस्तानां नाम भी प्रभृतयः एते ये धातवः सन्ति तेषाम् अभ्यस्तानाम् उभय अभ्यस्तमिति जानीमः। पीति लसार्वधातुके परे, पित् लसार्वधातुकम् एकवचने एव खलु भवति। नाम मिपि सिपि क्षन्तव्यं तिपि सिपि मिपि च प्रत्ययात् पूर्वमुदात्तं स्यात्। प्रत्ययात् पूर्वः यः वर्तते अच्, तस्य स्वरः उदात्तः भवति। उदात्तधर्मः सः भवति, उदात्तधर्मा सः भवति, एवं खलु इत्यस्ति। तर्हि मूले तु हु धातोः एव उदाहरणं साक्षात् कथयन्नस्ति इति मम भाति। भी धातोः उदाहरणं व्याख्यात्रा उक्तं बिभेति न वा। निभिभये इत्यस्य इदमुदाहरणं भवति। अतः तस्य बिभेति नाम अभ्यस्तसंज्ञकः यः वर्तते बिभे इति एतावान् यः भागः, तत्र बि इत्यत्र विद्यमानस्य प्रकृतसूत्रेण नाम प्रत्ययात् पूर्वं नैव नियमः।
किमुक्तं सूत्र लसार्वधातुके परे प्रत्ययात् पूर्वम् उदात्तं स्यात् एवं खलु। लसार्वधातुकः बिभेति इत्यत्र तिप् इति प्रत्ययः भवति खलु, ति इति। ततः पूर्वं भे इत्यत्र भकारात् परतः विद्यमानः यः एकारः वर्तते तस्य उदात्तत्वं भवति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जम् इत्यनेन एवं खलु। ति इत्यस्य यः इकारः वर्तते तस्य तु उदात्तस्य स्वरितः इत्यनेन स्वरितविधानमपि द्रष्टव्यम्। एवमेव ह्रीधातोः जिह्रेति विशेषाभावात् प्रायः मूले उदाहरणं न दत्तं स्यात् ग्रन्थकारेण इति अहं चिन्तयामि। एवं खलु। जिह्रेति अत्रापि तद् लसार्वधातुके किमुक्तं प्रत्ययात् पूर्वं नाम लसार्वधातुके परे प्रत्ययात् पूर्वम् उदात्तं स्यात् इति। बिभर्ति इत्यत्रापि तदेव जिह्रेति इत्यत्र ति इत्यस्मात् पूर्वम् ए इति यः वर्तते तस्य प्रकृतसूत्रेण उदात्तविधानम् एवं बिभर्ति बृहधातोः बिभर्ति इति उदाहरणं दत्तमस्ति। भ्रियामित् इति अभ्यासस्य त्वं क्व बिभर्ति इत्यत्र इति भावः। एतानि उदाहरणानि मूले न दत्तानि सन्ति, परन्तु वयम् एतानि व्याख्यातुः अनुरोधेन अत्र विचारं कृतवन्तः। इदानीं मूले यानि उदाहरणानि दत्तानि सन्ति येषां धातूनां तानि उदाहरणानि अपि पश्यामः। योग्निहोत्रं जुहोति इत्यस्ति। नाम अत्र यः अभ्यस्तसंज्ञकः अस्ति तस्य आदिः उदात्तः न भवति, परन्तु लसार्वधातुकप्रत्ययः यः परतः भवति ततः प्रत्ययात् पूर्वं विद्यमानस्य उदात्तविधानं भवति। जुहोति हुदानादानयोः इति खलु धातुः। लट् हु ल तिप् हु ति शप् हु शप्ति जुहोत्यादिभ्यः श्लुः शपः श्लुः हु ति द्वित्वं हु ति हु इत्यस्य गुणः हु होति अभ्यस्तसंज्ञा अभ्यासकार्यं कृत्वा तद् कुहोश्चु इत्यादिकं कृत्वा जुहोति। तिप् अत्र यः परतः वर्तते सः पित् लसार्वधातुकत्वं भजते। अतः अभ्यस्तसंज्ञकः प्रकृते जुहो इति ति इति प्रत्ययात् पूर्वं वर्तते। हो इत्यत्र हो इति तस्य ओकारस्य भीह्री भ्रूः मदजनधनदरिद्राजागरां प्रत्ययात् पूर्वं पिति इत्यनेन उदात्तत्वं भवति। अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। अवशिष्टम् अच्द्वयं प्रकृते अनुदात्तत्वं भजते। ति इत्यस्य यः इकारः तस्य तु उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं भवति इत्यपि द्रष्टव्यम्। मदधातोः उदाहरणं दत्तं। ममत्तु नः परिज्मा इत्यस्ति। ममत्तु नः परिज्मा ममत्विति व्याख्याता क्रियते। मदेर्लोट् मदी हर्षे इत्यर्थः। सम्यक्। बहुलं छन्दसि शपः श्लुः तेन भवति। अभ्यासद्वित्वम् अभ्यासकार्यादिकं कृत्वा मदत्तु इति भवति। दकारस्य चर्त्वात् तकारः लभ्यते। ममत्तु खरिच किल। ततः प्रकृते यत् सूत्रं वर्तते भीह्री भ्रूः मदजनधनदरिद्राजागरां प्रत्ययात् पूर्वं पिति इत्यनेन सूत्रेण तु इत्यस्मात् पूर्वं द्वितीयः यः म इति शब्दः दृश्यते तस्य अकारस्य उदात्तविधानं भवति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जं तु इत्यत्र यः उकारः तस्य तु उदात्तादनुदात्तस्य स्वरितः इत्यनेन सूत्रेण स्वरितविधानं च भवति इति भावः। सम्यक्। जजनत् इत्यपि अस्ति। जजनत् माता यद्वीरं दधनत्। जनधातोः जजनत् धनधातोः दधनत् इत्यस्ति।
तत्र व्याख्याता कथयति जनजनने नाम जजनत् इत्यत्र जनजनने, दधनत् इत्यत्र धनधान्ये, आभ्यां लेट् तिप् इतश्च एवं खलु इतिकारलोपः लेटोडाटो इति अडागमः भवति एवं खलु तिपः अडागमः एवं खलु। तर्हि किम् अडागमे सति जजनत् दधनत् इति जायते खलु, तत्र तदेव भीह्रि इत्यादिसूत्रद्वारा अत् इत्यस्मात् पूर्वं जजनत् इत्यत्र द्वितीयः यः ज वर्तते तत्र विद्यमानः अकारः उदात्तः भवति। दधनत् इत्यत्र अत् इत्यस्मात् पूर्वं ध यः वर्तते तस्य यः अकारः तस्य उदात्तत्वविधानं भवति। उभयत्रापि शेष अनुदात्तं पदम् एकवचनम् इत्यनेन शेषनिघातः भवति। ततः अनन्तरं नकारात् परतः यः अकारः तस्य उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं भवति इति विशेषः। सम्यक्। दरिद्रा धातोः उदाहरणं मूले नास्ति, व्याख्याता कथयति दरिद्राति इत्यस्ति। तर्हि प्रकृते दरिद्रा इति धातुः भवति, इत्यपि परतः तदेव लसारुधातुके ति प्रत्यये परतः तस्मात् पूर्वं द्रा इत्यत्र विद्यमानः यः आकारः वर्तते तस्य आकारस्य तत्र प्रकृतभीह्रिभृ इत्यादिसूत्रद्वारा उदात्तत्वं भवति। शेषनिघातादिकं सर्वं पूर्ववत् अत्रापि ज्ञेयं। समीचीनम्। अन्तिमम् उदाहरणं मूले दत्तमस्ति जागृधातुः, यः अन्तिमः धातुः वर्तते सूत्रे जागर्षित्वम् इत्यत्र वर्तते इति वर्तते उदाहरणं। जागृनिद्राक्षये इत्युक्तमेव खलु। अतः प्रकृते तदेव जागृ इति धातोः लट् मध्यमपुरुषे एकवचने सि प्रत्ययः भवति। शप् अधिप्रभुभ्यः शपः इत्यनेन तस्य लुक् भवति। जागृ सि धातोः गुणः एवं खलु। जागर् सि षत्वं भवति, जागर्षि इति भवति। ततः प्रकृतसूत्रेण भीह्रिभ्रि इत्यादिना षि एतस्मात् पूर्वं तत्र गर् इत्यत्र यः अकारः वर्तते तस्य अकारस्य उदात्तत्वं भवति। ततः अनुदात्तं पदमेकवर्जं, ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन षि इत्यत्र विद्यमानः यः इकारः तस्य स्वरितविधानं भवति। इमानि उदाहरणानि। व्याख्याता तु जागर्ति इति कथयन्नस्ति, तदपि उदाहरणं सम्भवत्येव किल। इदानीमत्र अग्रे मूले अनुक्तः परन्तु मूलसम्बद्धः नाम सूत्रसम्बद्धः विचारः कश्चन उद्ग्रन्थस्थः व्याख्यात्र उच्यमानः वर्तते। सकृत् पठामः यावत् शक्यम् अवगन्तुं यत्नं कुर्मः। कथयति ननु पूर्वग्रहणं व्यर्थं। सूत्रे पूर्वग्रहणं कृतमस्ति खलु, प्रत्ययात् पूर्वम् इति। पूर्वग्रहणं व्यर्थं प्रत्यये पिति इत्येव उक्ते, पिति इत्येव उक्ते, तस्मिन् इति निर्दिष्टे इति पूर्वस्यैव खलु भविष्यति, तस्मिन् इति निर्दिष्टे पूर्वस्य। सम्यक्। न च पितः पूर्वमेव कार्यभाग् यथा स्यात् पिदन्तं मा भूत् इत्येवमर्थं तदिति वाच्यं। किं पूर्वग्रहणं कथं पुनः सप्तमी निर्देशे तदन्तस्य प्रसङ्गः एतदेव ज्ञापयति। सौवर्यः सप्तम्यः सौवर्यः सप्तम्यः तदन्तसप्तम्यः इति। नाम स्वरसम्बद्धाः याः सप्तम्यः वर्तन्ते ताः तदन्तसप्तम्यः भवन्ति इति प्रकृतसूत्रे पूर्वग्रहणं ज्ञापयति। तेन किं सिद्ध्यति इति चेत् तत् कथयति। तेन उपोत्तमं रिति ऋत् प्रत्ययान्ते उपोत्तमम् उदात्तं भवति। सम्यक्। चङ्न्यदर्स्यां ञन्तस्य इत्यर्थः न तु रिति परतश्चङि परतः इति। नन्वेवं चतुरश्यसि इत्यत्रापि शसन्तस्य प्राप्नोति शसग्रहणसामर्थ्यान्न भविष्यति। सम्यक्। यदि हि चतुरश्यसि इत्यनेन शसः उदात्तत्वम् इष्टं स्यात् तथा ऊडिदं पदाद्यपुमैद्युद्भ्यः इत्यस्य अनन्तरं चतुरश्चेत्येव ब्रूयात्। तत्र असर्वनामस्थानग्रहणानुवृत्त्या षट्चतुर्भ्यः हलादिः इति हलादेः उदात्तविधानाच्च शस एव भविष्यति इति।
अस्तु, परन्तु अत्र मुख्यतया यदुक्तं किं किं ज्ञापकं नाम सौवर्यः सप्तम्यः तदन्तसप्तम्यः इति सिद्धान्तः प्रकृतसूत्रे तत्र पूर्वग्रहणेन ज्ञापितः भवति। अस्य सिद्धान्तस्य अग्रे अपेक्षा यत्र यत्र मूले अनुभूता भविष्यति तत्र तत्र वयं चर्चां करिष्यामः। परन्तु शेखरे अयं विचारः संक्षेपेण आनीय अत्र ग्रन्थकारेण व्याख्यात्र स्थापितः वर्तते। शेखरे तु महान् विचारः अत्र अस्माभिः द्रष्टुं शक्यः। एवं तर्हि अद्यतनपाठः अस्माभिः अत्रैव उपसंह्रियते। लित्स्वरविधानम् आदाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैरूण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च धातुस्वरप्रकरणस्यास्य प्रथम एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।